हस्तं प्रक्षाल्य ओं केशवाय स्वाहा नारायणाय स्वाहा माधवाय स्वाहा सखिंद्रे गोविंद धर्मसूत्राय मातृविक्रमाय वामनाय मातृधराय ऋषिकेशाय मान पद्मनाभाय दामोदराय सिंहसवादेवाय नमः पुष्पमाय मान अदक्षिणाचिन्माय नमः संकेन्द्राय नमः श्रीकृष्णाय नमः श्रीकृष्णपरब्रह्मणे नमो नमः उत्तिष्ठन्तो बुद्धिदाताये देहे बुम्बारकः ब्रह्मकर्मसमारभे उत्तिष्ठन्तो बुद्धिदाताये देहे बुम्बारकः ब्रह्मकर्मसमारभे ब्रह्मकर्मसमारभे रक्षोपरक्षः रक्षा आन्दारिगावे रक्षा आन्दारिगावे रक्षोपरक्षः संवत्सराणामध्ये विश्वावसनम्वत्सरे दक्षिणायने पुष्यमासंया कृष्णपक्षंया चतुर्दशीया आवादितानिवार्ताय आस्थिरवार्ताय शुभनक्षत्रा शिवयोगं गणा विशेषविष्टायाम् अस्यां शुभऋतौ श्रीमान् अहं वै गोत्रभवत्यां नानागृहोत्रभवत्याम् अस्माकं वस्याहं धर्मादकामोक्षाः फलवशाद्धा फलविद्धम् इष्टकाम्याद्धा फलवशाद्धा फलसिद्ध्यर्थं श्री विश्वसेनदेवता आत्माञ्जायामि लक्ष्मी श्रीमन्नारायण గణపతిని అటు విష్ణు విశ్వసేనుడిని అంటే గణపతితో పాటు విశ్వసేనుడు ఆ విశ్వసేనుడు ఆవాహన చేయాలి ఇప్పుడు నేను జయామి ఆవాహయామి ఆసనం నవత్యాగం గణానామాదీనాం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పద ఆనసనభూగణిం ఆవాహయామి శ్రీ విశ్వసేనదేవతాత్మా జాయామి జనజుమి ఆవాహయామి ఆసనం నవత్యామి అష్టయోః అజ్జం దర్పాదయో అపాద్యదేవతా ఆత్మా పూరి అష్టయోః अष्टयोः अर्जन्वादयो आपाद्यं दपत्यामि मुखे तत्थाजन्यं दपत्यामि मूर्तलील्पयं प्रक्षा चडकविधिप्रकारेण शुद्धोदकेयामि पञ्चामृतपुनशुद्धोदकेन स्नापयामि स्नानादं कुङ्कुमानि नमत्वयामि श्रीमहागणितात् श्रीविश्वसेनदेवतात्मः अलगणादं कुङ्कुमानि नमत्यामि वस्त्रान्धारयामि प्रातम् अक्षतां नमत्यामि ओं श्रीमहागणितात् श्रीविश्वसेनदेवतात्मः पुष्पमालिकं पुष्पाणि पूजयामि अक्षतां नमत्यामि श्रीमहागणितात् श्रीविश्वसेनदेवतात्मः यदा चतुरां पूजान्तिकरिष्ये ओं तुमुख एकदं सस्य कविलोककन्दकः लम्भोदरो अभिग्रहविग्रहादोमकेतवाचन्द्र गणतीर्न पत्स्कन्दोजः गं गणतिमः श्रीमहागणितात् श्रीविश्वसेनदेवतात्मः नानाविध परिमलाः वस्त्राः विश्वामदिष्यामि ओमनस्पत्यो आग्रेयदेवानां रूपकल्पान् रुक्माग्रापयामि ओं श्रीमहागणितात् श्रीविश्वसेनदेवतात्मः रुक्माग्रापयामि साक्षादीपं दर्शयामि पुरातम् अक्षतां नमत्यामि दुग्धान्तं सुधायः ओन्दरेण्यं भद्रधीर्येण पूर्वयादे अमृतं ओं मृडाय स्वाहा ओं प्राणाय स्वाहा ओं समानाय स्वाहा ओं ब्रह्मणे स्वाहा नारिकेलकण्डकम् अटवीफलं मोक्षाफलम् आय विघ्नविनाशने अनुदाय वर्धमोक्षये नमः एकदत्ताय विष्णे वक्रतुण्डाय देवी अन्वादन्ते प्रचोदयादे गं गणपते वेदोत्पादं दर्शयामि ओं ह्रीं क्लीं क्लीं ग्लौं ग्लं गणपतये वरवरद सरदनं भेवतमानाय स्वाहा श्री काणिपाकप्रसिद्धिविनायक स्वामी देवतात्मा वेदोत्पादं दर्शयामि प्रातःस्कारान् समर्पयामि रक्षाय सर्वत्रं सर्वं भेदे ओं शतमानं भवति प्रक्षेपेन्द्रप्रतिष्ठते धनं धान्यसम्मत्तं दीर्घामाय ओं यज्ञेन यज्ञवैदन्तदेवात्मासं पुनरगमनाय च मन्त्रहीनं क्रियाहीनं भक्तिहीनं जगदीश्वर यत्पूजितं मया देव परिपूर्णं समस्ते अनिय जानीय आवाहनादि षोडश उपचारपूजा फलसिद्धिरस्तु श्री काणिपाकवर्तिसहिता श्री विश्वसेनदेवतात्मा यथाशक्ति षोडशोपचारपूजा फलसिद्धिरस्तु यदा दानं प्रवेशयामि स्वस्थानं प्रवेशयामि देवी श्रीमन्महानन्दे महादेवी अन्नो लक्ष्मी प्रचोदयादे गोमादेवता महालक्ष्मी महाध्यायामि आवाहयामि स्थापयामि पूजयामि मुखे नमस्करोमि अष्टयोः अर्घ्यमादयो आवाह्यं समर्पयामि मुखे स्नानं समर्पयामि कामदेवीरूपेण महालक्ष्मीदेवताभ्यां कामदेवीरूपेण आवाहनं करिष्ये आवाहयामि स्थापयामि पूजयामि मुखे नमस्करोमि अष्टयोः अर्घ्यं दर्पयामि अत्र लगभग अत्र गातं विज्ञाया गातं लिखपदे देवी एकस्तरस्नः स्वर्गाणि दीर्घा वर्णः अनन्नः अस्तमिदवरे च
Sangrusde, Om Amste, Saha Agasta Agpa, Aspalisda Angram, Gurege Shaklam, Itmanja Vata, Tadana Vede, Asma Agraja, Dira Ado Albuja, Itmurja Avija, Deva Agunda Hanam, Amam Veda Havim, Wonderful Natum, Great make the play and స్వామి పూజలో ఉంటాడని చెప్పు మన చేయమని చెప్పి అరగంట తర్వాత पुष्पमार्ग पुष्पाणि पूजयामि नूतना आदम पुष्पमार्ग पुष्पाणि पूजयामि अलंकरण आदम पुष्पमार्ग पुष्पाणि पूजयामि अक्षिदानि समर्पयामि पुष्पाणि पूजयामि अक्षिदानि समर्पयामि नमः ओम नारायणाय नमः ओम माधवाय नमः ओम गोविंदाय नमः ओम श्रीधराय नमः ओम श्रीकेशाय नमः ओम पद्मनाभाय नमः ओम भागवताय नमः ओम संकर्षणाय नमः ओम वासुदेवाय नमः ओम कृष्णाय नमः ओम अनंताय नमः ओम पुरुषोत्तमाय नमः ओम अनंतनाथाय नमः अच्युताय नमः ओम जनार्दनाय नमः कृष्णाय नमः कृष्ण परब्रह्मणे नमः कामदेवं Alhamdulillah, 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 kerja bawa kerja malam, kerja malam doaina, selalu buatin masa mali, maham, terima kerja mana ada, apa abispa manusiamin, kamu dirum, segala ada, apa abispa manusia untuk mengagrabi kami. Dopam. Agrabi kami ko umur juga, ini terlibat orang, juga esok mengagrabi kami, acilan dapat kami. Magrabi yang saja di Sam pag nilalbarko para ano ko parta video la. Kasi sa pag nilalbarko.
మోదకం సర్వతం మహానైవేద్యం నివేదయామి పరవే నైవేద్యం దర్శయామి నాగ నైవేద్యం దర్శయామి తాత్కాలికం భూర్దో ఇలామం ఆర్యం దర్శయామి అస్తో దర్శయామి పాదో దర్శయామి ఇక ఆర్యం దర్శయామి సుఖలి ఐసా ताम प्रकाशिनी प्रस्तुत बालकरण के आदिनं या दीजन देवल सुप्रमाण इत्यादि में जिन जगत भाई नामन आदिनं व्यावेन वेदो अमर प्रादंदर यावेन Thank you.